Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will chant Chandrasekhara Ashtakam. Reciting Chandrasekhara Ashtakam makes us realize that one who takes the refuge of God Shiva will no longer be affected by untimely death as well as from difficulties. The devotees who recite this divine hymn will also be free from their sorrows and sufferings, and they will be blessed with good fortune by the mercy of God Shiva. भेषजं भवरोगिणा मखिलापदा मपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भक्तिमुक्तिफलप्रदं सकलागसङ्गनिबर्हनं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः. भेषजं भवरोगिणा मखिलापदा मपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भक्तिमुक्तिफलप्रदं सकलागसङ्गनिबर्हनं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः. भेषजं भवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भक्तिमुक्तिफलप्रदं सकलागसङ्गनिबर्हनं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः. भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमं सोमवारिण भूहुतासन सोमपाद्यखिलाकृतिं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः. भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमं सोमवारिण भूहुतासन सोमपाद्यखिलाकृतिं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः. भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमं सोमवारिण भूहुतासन सोमपाद्यखिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः. विश्वसृष्टिविधायकं पुनरेव पालनतत्परं संहरं तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितं चन्द्रशेखर माश्रये मम किं
करिष्यति वै यमः। विश्वसृष्टि विधायकं पुनरेव पालन तत्परं संहरं तमपि प्रपञ्च मशेषलोक निवासिनं क्रीडयन्त महर्निशं गणनाथ यूथ समन्वितं चन्द्रशेखर माश्रये मम किं करिष्यति वै यमः। विश्वसृष्टिविधायकं पुनरेव पालनतत्परं संहरं तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूथसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। मृत्युभीत मृकण्डुसूनु कृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत्। पूर्णमायुररोगता मखिलार्थसम्पदमान्दरं चन्द्रशेखर एव तस्य ददाति मुक्तिमयतन्तः। मृत्युभीत मृकण्डुसूनु कृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत्। पूर्णमायुररोगता मखिलार्थसम्पदमान्दरं चन्द्रशेखर एव तस्य ददाति मुक्तिमयतन्तः। मृत्युभीतमुकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कृत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत्। पूर्णमायुररोगतामखिलार्धसम्पदमान्दरं चन्द्रशेखर एव तस्य ददाति मुक्तिमयतन्ततः। चन्द्रशेखर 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 पाहि मां। चन्द्रशेखर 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 रक्ष माम्। चन्द्रशेखर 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 पाहि मां। चन्द्रशेखर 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 रक्ष माम्। इति श्री शिव रहस्यान्तर्गते शिवाख्ये मार्कण्डेय कृतं श्री चन्द्रशेखराष्टकं सम्पूर्णम्। इति श्री शिवरहस्यान्तर्गते शिवाख्ये मार्कण्डेय कृतं श्री चन्द्रशेखराष्टकं सम्पूर्णम्। यदक्षर पदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव चन्द्रशेखर नमोऽस्तु ते। विसर्ग बिन्दु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व
चन्द्रशेखर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष चन्द्रशेखर यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव चन्द्रशेखर नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व चन्द्रशेखर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष चन्द्रशेखर. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.